नीतिशास्त्रामृतं धीमान् अर्थशास्त्रमहो दधेः य उदध्रे नमस्तस्मै विष्णुगुप्ताय तेजसे। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। नमः सर्वेभ्यः। स्वागतम्। अस्मिन् भागे वयम् आदौ सप्तानाम् अङ्गानां नामानि ज्ञास्यामः। ततः प्रथमस्य अङ्गस्य राज्ञः विनयविचारान् अवगच्छामः। तत्र आदौ सप्तानाम् अङ्गानां नामानि कानि इति पश्यामः। सप्ताङ्गं राज्यम् इति कथनेन तत्र सप्त इति शब्देन सप्त किञ्चित् संख्या काचित् अत्र ज्ञायते। एवं च प्रत्येकं राज्यस्य उन्नत्यर्थं पालनार्थं सप्त अङ्गानि प्रधानानि भवन्ति इति सर्वेपि अर्थशास्त्रकाराः अङ्गीकुर्वन्ति। तत्र सप्ताङ्गं राज्यम् इत्यस्य सप्तानाम् अङ्गानां प्रकृतिरित्यपि व्यवहारः वर्तते। सप्त प्रकृतयः इत्यपि व्यवहारः तत्र दृश्यते। तत्र प्रथमम् अङ्गं भवति स्वामी, तस्य राजा इत्यपि व्यवहारः क्रियते। द्वितीयम् अङ्गं भवति अमात्यः, तृतीयम् अङ्गं भवति जनपदः इति, चतुर्थम् अङ्गं दुर्गः, पञ्चमम् अङ्गं कोशः, षष्ठम् अङ्गं भवति दण्डः, सप्तमम् अङ्गं भवति मित्रम् इति सप्त अङ्गानि राज्यस्य भवन्ति। पुनरपि वदामि, स्वामी, अमात्यः, जनपदः, दुर्गः, कोशः, दण्डः, मित्रम् इति राज्यस्य सप्त अङ्गानि उत सप्त प्रकृतयः इति। तत्र आदौ वयं प्रथमस्य अङ्गस्य अर्थात् स्वामिनः विषये ज्ञास्यामः। तत्र प्रथमम् अङ्गं स्वामी इति। आदौ स्वामी शब्दस्य व्युत्पत्तिम् अवगच्छामः। स्वम् अस्य अस्ति इति स्वामी। स्वं नाम किञ्चित् वस्तु, मदीयम् एतत् मदीयं वर्तते इति यद्वदामः स्वं किञ्चित् वस्तु, सम् रिसोर्सस् इति यद्वदामः, तत् स्वं यस्य अस्ति सः स्वामी इति उच्यते। द पर्सन् हू पोसेसेस् समथिङ्ग् इस् काल्ड् स्वामी इति आङ्ग्लभाषायां यदि वक्तव्यं। यस्य सविधे किञ्चित् वर्तते सः स्वामी इति उच्यते। उदाहरणार्थम् इदानीं मत्सविधे दूरवाणी वर्तते, जङ्गमवाणी दूरवाणी वा वर्तते। दूरवाणी मत्समीपे वर्तते इति कृत्वा तत् स्वं मदीयम् अस्ति इति कृत्वा तस्य स्वामी अहं भवामि। दूरवाण्याः स्वामी स्वं, दूरवाणी अत्र स्वं, तत् मयि अस्ति इति कृत्वा अहं तस्य स्वामी, तस्याः स्वामी इति। स्वामी इत्यस्यैव अपरः व्यवहारः राजा इत्यपि दृश्यते। राज्ञः राजा इति शब्दस्य व्युत्पत्त्यादिकम् अस्माभिः पूर्वस्मिन् भागे दृष्टं। रञ्जयति प्रजाः इति राजा। रञ्जरागे इति धातोः औणादिके कनिन् प्रत्यये इदं रूपं सिद्ध्यति। राजा प्रकृतिरञ्जनात् इति कालिदासवचनमपि अत्र प्रसिद्धम्। अन्यापि काचित् व्युत्पत्तिर्विद्यते। राजते शोभते इति राजा। राजृदीप्तौ इति धातोः कनिन् प्रत्यये इदं रूपम्। एवं च उभयोः अपि धात्वोः कनिन् प्रत्यये राजा इति रूपं सिद्ध्यति। रञ्जरागे इति वा अस्तु, राजृदीप्तौ इति वा अस्तु, उभयोः अपि कनिन् प्रत्यये कृते राजा, राजन् इति प्रातिपदिकं, तस्मात् राजा इति शब्दः सिद्ध्यति। तत्र प्रथमा या व्युत्पत्तिर्वर्तते सा व्युत्पत्तिः प्रसिद्ध्यति, यतोहि महाभारतादिषु पुनः कालिदासकाव्येपि तत्र राजा प्रकृतिरञ्जनात् इत्युक्तत्वात् रञ्जरागे इति धातोः औणादिके कनिन् प्रत्यये इदं रूपं सिद्ध्यति इति यदुक्तं तद्युज्यते।
अस्तु, इदानीम् अयं राजा कीदृशः स्यात्, राज्ञा किं किं कर्तव्यम् इति विषये कौटिल्यः अर्थशास्त्रस्य प्रथमे अधिकरणे विनयाधिकरणे राज्ञः विनयविषये चर्चां करोति। अत्र प्रायः यदा वयं विनयशब्दस्य प्रयोगं कुर्मः, लोके विनयशब्दः ह्यूमिलिटी इत्यर्थे प्रसिद्धः, परन्तु न तथा अस्मिन् शास्त्रे। अत्र विनयशब्दः विशेषेण नयति, शिक्षयति, शिक्षणं प्राप्नोति, विनयशब्देन शिक्षणम् इत्यर्थः। विनयाधिकरणम् इत्यनेन राज्ञः शिक्षणं कथं स्यात् इति चर्चा क्रियते। सम्पूर्णे विनयाधिकरणे राजा कान् विषयान् सम्पूर्णे विनयाधिकरणे राजा केषां विषयाणाम् अध्ययनं कुर्यात्, कान् विषयान् जानीयात् इत्यस्मिन् विषये कौटिल्यः ब्रवीति। तत्र आदौ सर्वादौ कौटिल्यः बलं ददाति विद्याविषये। विद्याविहीनः पशुः इत्युक्तत्वात् विद्यायाः माहात्म्यं वर्णयति कौटिल्यः। तत्र काः विद्याः राज्ञा अध्येतव्याः, अतः यः राजा भविष्यति भाविनि काले तेन काः विद्याः अध्येतव्याः इत्यस्मिन् विषये तत्र प्रथमः अध्यायः आरभ्यते, विद्यासमुद्देशः इति। प्रथमं प्रकरणम् इति वा वदन्तु, प्रथमे अध्याये प्रथमं प्रकरणं, तत्र इदं सूत्रं विद्यासमुद्देशः इति। अत्र विद्याः काः अध्येतव्याः इति विषये चर्चा विधीयते। तत्र आदौ प्रथमा पङ्क्तिः उल्लिख्यते, आन्वीक्षिकी त्रयी वार्ता दण्डनीतिश्चेति विद्याः इति। आन्वीक्षिकी त्रयी वार्ता दण्डनीतिः इति चतस्रः विद्याः अध्येतव्याः इत्याशयः। प्रत्येकं विद्यायाः विषये आदौ ईषदिव अवगच्छामः। आन्वीक्षिकी नाम, आदौ अन्वीक्षा शब्दस्य अर्थम् अवगत्य ततः आन्वीक्षिकीम् अवगच्छामः। अनु अर्थात् पश्चात्, अनुशब्दस्य पश्चात् इत्यर्थः। ईक्षा दर्शनं, पश्चात् ईक्षा अन्वीक्षा, अनु ईक्षा अन्वीक्षा। यस्य ग्रन्थस्य शास्त्रस्य वा विषयः अन्वीक्षा अस्ति तत् शास्त्रं सा विद्या आन्वीक्षिकी इत्युच्यते। इत्युक्ते पुनरवलोकनम् इति वक्तुं शक्यते। पुनः दर्शनम् अथवा पुनः पुनः अवलोकनं, पुनः पुनः दर्शनम्। अस्य आन्वीक्षिक्याः अपरं लक्षणम् उच्यते, आन्वीक्षिकी आत्मविद्या स्यात् इति। इदं लक्षणम् अर्थात् इदं वाक्यं कामन्दकस्य नीतिसारः इति ग्रन्थे उपलभ्यते। आन्वीक्षिकी आत्मविद्या स्यात् इति। एवं च आत्मविद्यार्थं पुनः पुनः आत्मावलोकनं कर्तव्यम् इत्यपि सिद्ध्यति। एवं च आन्वीक्षिकी नाम एकस्यैव विषयस्य यावत् स्पष्टता न भवति तावत् पुनः पुनः अवलोकनम्, अथवा पुनः दर्शनेन नूतनज्ञानस्य प्राप्तिः। कदाचित् एकं ज्ञानं प्राप्तं स्यात्, पुनरवलोकनेन कदाचित् ज्ञानान्तरमपि प्राप्येत इति धिया एषा विद्या या अस्ति सा विद्या विविधान् मार्गान् सूचयति पुनः पुनः अवलोकनार्थं, पुनः पुनः दर्शनार्थम्। आत्मविद्या अपि तथैव खलु। पुनः पुनः दर्शनेन आत्मा ज्ञातः भवति। भवतु, अस्मिन् विषये अग्रे इतोपि ज्ञास्यामः। ततः पूर्वम् अन्याः विद्याः काः इति अवलोकयामः। त्रयी इति द्वितीया विद्या। त्रयी नाम त्रयाणां समाहारः त्रयी। त्रयः के इति
वयं क्रमेण तदपि द्रक्ष्यामः। अत्र तु वेदः इत्यर्थः। वार्ता वृत्यते वर्तते अनेन इति वार्ता इत्युक्ते जीवननिर्वाहणार्थं यदपेक्षितं तदर्थं यदपेक्षितं जीवननिर्वहणार्थम् अथवा राज्यनिर्वहणार्थं यदपेक्षितं तदित्यर्थः वार्ता। एकोनॉमिक्स इति आङ्ग्लभाषायां यदि वक्तव्यम् एकोनॉमिक्स। दण्डनीतिः दण्डनीतिः अस्मिन् विषये विस्तरेण पश्चात् ज्ञास्यामः। सारल्येन यदि वक्तव्यं राजनीतिः इति यः शब्दः अस्ति तस्यैव दण्डनीतिः इत्यपि व्यवहारः प्राचीनेषु ग्रन्थेषु दृश्यते। यः राजा एतासु चतुस्रुषु विद्यासु प्रवीणः भवति सः अनन्यां पृथिवीं भुङ्क्ते। सः बहुकालं यावत् चिरकालं यावत् सः राजस्थाने आत्मानं नियोज्य प्रजापालनतत्परः प्रजासंरक्षकः भवति। विद्याविनीतो राजा हि प्रजानां विनये रतः अनन्यां पृथिवीं भुङ्क्ते सर्वभूतहिते रतः इति तत्र कौटिल्यवचनं। भवतु चतस्रः विद्याः इत्युक्तं, परन्तु किं चतस्रः अपि विद्याः सर्वैः अपि आचार्यैः अङ्गीक्रियते इति चेन्न। तत्र मनुशिष्याः वदन्ति आन्वीक्षिकी त्रयी वार्ता दण्डनीतिश्चेति विद्याः, तिस्र एव विद्याः तत्र। इतना भाग काटना है, फिर से बोल रहा हूँ। तत्र मनुशिष्याः वदन्ति त्रयी वार्ता दण्डनीतिश्चेति मानवाः। फिर से अत्र मनुशिष्याः मानवाः वदन्ति त्रयी वार्ता दण्डनीतिश्चेति, तिस्र एव विद्याः इति तेषां मतम्। अत्र कुतः मया मनुशिष्याः इत्युच्यन्ते इत्युक्ते अधुना उपलभ्यमाने मनुस्मृतौ तत्र चतस्रः विद्याः इत्येव मनुः ब्रवीति, परन्तु कौटिल्यः मानवाः इत्येव शब्दं प्रयुङ्क्ते इति कृत्वा मनुशिष्याः प्रायः पश्चात् काले मनुशिष्याणाम् इदं मतं स्यात् यत् तिस्र एव विद्याः इति। भवतु त्रयी वार्ता दण्डनीतिश्चेति मानवाः। कुतः अन्वीक्षिकी निराक्रियते इति चेत् तत्र कौटिल्य एव ब्रवीति, तेषाम् आशयं ब्रवीति त्रयी विशेषो ह्यान्वीक्षिकीति। त्रयी विशेषः त्रय्यामेव अन्वीक्षिकी विद्यते इति कृत्वा पुनः पृथक् अन्वीक्षिक्याः अध्ययनं नापेक्षितम्। यतोहि पूर्वमपि उक्तम् आन्वीक्षिकी आत्मविद्या स्यात्। उपनिषत् वेदस्यैव भागः, त्रय्याः एव भागः उपनिषत्। एवञ्च उपनिषदध्ययनकाले एव अन्वीक्षिक्याः अध्ययनं स्वयं सम्भवति इति कृत्वा पृथक् अन्वीक्षिक्याः अध्ययनं मास्तु इति मनुशिष्याणां मानवानां मतम्। आस्तां तावत् इति मनुवत् इति मानवानां मतं। बार्हस्पत्याः तु त्रयीमपि नाङ्गीकुर्वन्ति। तेषां मते वार्ता दण्डनीतिश्चेति विद्याः न आन्वीक्षिकी अपेक्षिता न वा त्रयी अपेक्षिता। संवर्णमात्रं हि त्रयी लोकयात्राविदः इति ब्रूते सः। अत्रापि बार्हस्पत्याः इति कथनात् बृहस्पतिशिष्याः इत्यवगन्तव्यं। यतोहि पुनः बृहस्पतिसूत्रे तु इतोपि एकः विशेषः नाम तत् दण्डनीतिरेकैव विद्या इत्यपि कदाचित् सः प्रतिपादयति। अत्र कौटिल्यानुसारं बृहस्पतिशिष्याः विद्याद्वयमेव अङ्गीकुर्वन्ति, वार्ता दण्डनीतिश्चेति। संवरणकारणमपि वदन्ति, संवरणमात्रं हि त्रयी, संवरणं नाम आच्छादकम्। इदानीं किं भवति, राजा यदि आस्तिकः भवति अर्थात वेदविचारान् अङ्गीकरोति, वेदप्रमाणम् अङ्गीकरोति, तर्हि प्रजा अपि वेदप्रमाणम् अङ्गीकरोति। तेन प्रजा धर्माधर्मविवेकं जानाति। तेन प्रजाः धर्माधर्मविवेकं जानन्ति।
अधुना यदि राजा त्रयीं नाधीते, त्रयीविचारान् यदि न वेत्ति, तर्हि प्रजा अपि कदाचित् तस्मिन् मार्गे आत्मानम् अनुवर्तयितुं नेच्छेत्। यहाँ से फिर से, यदि राजा त्रयीं नाधीते, त्रय्याः पालनं न करोति, तर्हि प्रजाः अपि तत्पालनं न करिष्यन्ति। अतः राज्ञा त्रयी संवरणरूपेणैव तत्र मया त्रयी अधीता इति दर्शनमात्रं, मया त्रयी अधीता इति दर्शयितुमेव सः प्रयत्नं कुर्यात्, विशेषरूपेण त्रय्याः अध्ययनं नापेक्षितम्। त्रयी ज्ञानवन्तः अन्ये तत्र विद्वांसः तस्य सभायां भविष्यन्त्येव इति उक्त्वा त्रय्याः अपि निराकरणं कुर्वन्ति बार्हस्पत्याः। धनु इयमत्र जिज्ञासा स्यात्, बृहस्पतिः देवगुरुः, कथं तावत् बृहस्पतिः इत्थं ब्रवीति इति। तत्र ऋग्वेदस्य सायणभाष्ये एका कथा प्रसिद्ध्यति, यत्र एवमुच्यते, कदाचित् दैत्याः सर्वेपि तत्र गुरुकुले अध्ययनार्थम् आसन्नाः आसन्। तदा बृहस्पतिः शुक्ररूपं धृत्वा तत्र आगत्य तान् बोधयति स्म। कञ्चित् कालानन्तरं शुक्राचार्योऽपि आयाति। द्वावपि शुक्राचार्यवद् दृश्येते, कथं द्वौ शुक्राचार्यौ इति दैत्यानां तत्र मतिभ्रान्तिः। उभावपि स्पर्धतः अहं शुक्राचार्यः इति। अस्याम् अवस्थायां निर्णयस्वीकारे दैत्यानां दानवानां सर्वेषामपि क्लेशः सञ्जातः। तदा बृहस्पतिः स्वयमेव सूचयति एकम् उपायं। शुक्ररूपी बृहस्पतिः यः अस्ति सः सूचयति एकम् उपायं। किमिति? तत्र सः सूचयति, आवाम् उभावपि स्वकीयं मतम् उपस्थापयावः, यस्य मतं भवद्भ्यः सर्वेभ्यः रोचते स एव भवतां गुरुः इति। तदा शुक्राचार्यः धर्ममार्गावलम्बी आसीत्। सः धर्ममार्गमेव इच्छति स्म। अतः सः धर्ममार्गानुसारं व्याख्यानं करोति। बृहस्पतिः दैत्यान् स्वमार्गभ्रष्टान् कर्तुं तत्र सः स्वकीयं मतं, यत्र त्रय्याः प्रवेशोऽपि नास्ति, तादृशं मतम् उपस्थापयति। दैत्याः युक्तायुक्तविवेकताम् अनवगच्छन्तः इदमेव चिन्तयन्तः यत् सुखमेव सर्वम्, अर्थकामावेव प्रधानौ इति मन्वानाः ते बृहस्पतिवचनं, शुक्ररूपिणं बृहस्पतिम् अङ्गीकुर्वन्ति। भवानेव अस्मद्गुरुः इति कथयन्ति। तदा तेषाम् आशयं ज्ञात्वा तान् बृहस्पतिः यद् बोधयति, यां दण्डनीतिं बोधयति, यम् अर्थशास्त्रं बोधयति, तत्र वार्ता दण्डनीतिश्चेति विद्याः इति कथयन्ति इति कथा काचित् प्रसिद्धा आस्तां तावत्। अतः अयं बृहस्पतिः यद्यपि धर्मावलम्बी त्रयीं प्रमाणत्वेन स्वीकरोति, तथापि सायणभाष्यानुसारम् इत्थं किञ्चित् प्रवृत्तं स्यात् तस्मिन् काले, अतः तथा अभूत् इति कथयन्ति। भवतु। औशनसाः शुक्रशिष्याः दैत्याः दानवाः पश्चाद्ये आगताः, तेषां कथनमस्ति दण्डनीतिरेकैव विद्या इति। यतोहि सर्वाः अपि विद्याः अस्यामेव विद्यायां प्रतिबद्धाः सन्ति। दण्डनीतिः अस्ति चेत् सर्वान् कथमपि इत्युक्ते प्रजाः धर्ममार्गे नेतुं शक्याः। दण्डः अस्ति चेत् पर्याप्तम् इति तेषाम् आशयः। दण्डः इत्यस्य गवर्नेन्स् इत्यर्थः, दण्डः इत्यस्य पनिष्मेण्ट् इत्यपि अर्थः अस्ति। ताडनं, भर्त्सनं, कोशागारे स्थापनम् अथवा धनस्वीकारः, एतत् सर्वमपि दण्डे आयाति। चतुरङ्गबलं सैन्यमपि दण्डः। एवं दण्डविषये वयं पश्चात् विस्तरेण ज्ञास्यामः। एवम् औशनसाम् अयम् आशयः यत् दण्डनीतिरेकैव विद्या, तस्यां हि सर्वविद्यारम्भाः प्रतिबद्धाः।
एवं सर्वेपि पूर्व केचन मानवाः बार्हस्पत्याः औशनसाः एतेषां सर्वेषां मते आन्वीक्षिकी नापेक्षिता इति ज्ञायते। बार्हस्पत्यानाम् औशनसां मते त्रयी अपि मास्तु, पुनः औशनसां मते वार्ता अपि मास्तु, परन्तु चाणक्यः ब्रूते चतस्रः अपि एव विद्याः इति कौटिल्यः। चतस्रः अपि विद्याः अध्येतव्याः इति कौटिल्यः वदति। कुतः आन्वीक्षिकी अध्येतव्या तदादौ ज्ञास्यामः। तत्र आन्वीक्षिकी युक्तायुक्तविवेकतां ददाति। परलोकः अस्ति इति प्रतिपादनीयं यदि तर्हि प्रमाणविज्ञानम् अपेक्षितम्। आन्वीक्षिकी इत्येतत् प्रमाणविज्ञानमपि। यथा वयं वदामः खलु प्रत्यक्षम् अनुमानम् उपमानं शाब्द इति प्रमाणानाम् अध्ययनं कुर्मः। तानि प्रमाणानि आन्वीक्षिकी विद्यायामेव निहितानि। अतः प्रमाणं विना लोकः कमपि अंशम् अवगन्तुं सिद्धः न भवति इति तु निश्चप्रचम्। देवः अस्ति, देवः नास्ति, देवः अस्ति इति वक्तव्यं यदि तर्हि प्रमाणमपेक्षितम्। ईश्वरसत्तां कथम अंगीकुर्यात् प्रजाः, फिर से बोल रहा हूँ, ईश्वर सत्तायाः अंगीकरणे अपि किंचित् प्रमाणमपेक्षितं लोकस्य। यदि राजा आन्वीक्षिकी विद्यां जानीयात् तर्हि सः वेदप्रमाणम्, ईश्वरप्रमाणं, लोकप्रमाणं, परलोकप्रमाणं सर्वमपि प्रमाणम् उपस्थापयितुं समर्थः भविष्यति। पश्चात् वयम् एकां कथामपि पश्यामः यत्र आन्वीक्षिक्याः बलं दृश्यते। ताः विद्याः आन्वीक्षिक्यां दर्शनानि आयान्ति। यद्यपि चाणक्यकाले प्रसिद्धानि दर्शनान्यासन् साङ्ख्यं, योगः, लोकायतमिति। अतः चाणक्यः तेषां त्रयाणाम् उल्लेखं करोति ग्रन्थे। साङ्ख्यं, योगः, लोकायतञ्चेत्यान्वीक्षिकी इति ब्रवीति। तथापि अस्मिन् काले सर्वेषामपि दर्शनानां ग्रहणं भवितुमर्हति इति मे मतिः। यतोहि दर्शनानाम् उद्देश्यम् आत्मज्ञानं तथैव युक्तायुक्तविवेकज्ञानं, धर्माधर्मविवेकज्ञानम् एतत् सर्वमपि दर्शनैः अवगन्तुं शक्यते। आन्वीक्षिक्याः प्रयोजनं किम् इति चेत् चाणक्यः ब्रवीति, धर्माधर्मौ त्रय्याम् अर्थानर्थौ वार्तायां नयापनयौ दण्डनीत्यां बलाबले चैतासां हेतुभिः अन्वीक्षमाणा लोकस्योपकरोति व्यसनेऽभ्युदये च बुद्धिमवस्थापयति प्रज्ञावाक्यक्रियावैशारद्यञ्च करोति इति चाणक्यः ब्रूते। त्रय्यां धर्मः कः, अधर्मः कः, द्वयोः धर्मयोः परस्परसङ्घट्टे सति कः धर्मः आश्रयणीयः इत्येतद् आन्वीक्षिकी सूचयति। अर्थानर्थौ वार्तायाम्, अत्र अर्थानर्थशब्देन प्रॉफिट लॉस इत्यर्थः ग्राह्यः। एवं च अर्थानर्थौ वार्तायां, वार्ता इत्यनेन कृषिः, पाशुपाल्यं, वाणिज्यम् एतत् त्रितयं गृह्यते। एवं च एतेषु किं कर्म कदा कृते सति अर्थः, किं कर्म कदा कृते सति अनर्थः, कुत्र कृते सति अर्थः, कुत्र कृते सति अनर्थः, द्वयोः घट्टने सति कः अर्थः ग्राह्यः, एतत् सर्वं निश्चीयते आन्वीक्षिकी विद्यया। यदि आन्वीक्षिकी विद्या नाधीता स्यात् तर्हि एतत् ज्ञानं न स्यात्। ततः नयापनयो दण्डनीत्यां, नया अपनय नाम उभयथा अस्य आङ्ग्लभाषायाम् अनुवादः कर्तुं शक्यते। पॉलिसी नॉन पॉलिसी इति, पुनः जस्टिस इनजस्टिस इति। दण्डनीत्याम् एतदुभयं भवति। एतदुभयनिर्णयं दण्डनीत्यां यदि कर्तव्यं तर्हि आन्वीक्षिकी विद्या अपेक्षिता भवति। एवं च एतेषां बलाबलविचारः हेतुभिः कारणैः अन्वीक्षमाणा लोकस्य उपकरोति आन्वीक्षिकी। अन्विष्य पुनः पुनः दर्शनेन धर्माधर्मः, नयापनयः, अर्थानर्थादिकं
दृष्ट्वा बलाबलमेतेषां दृष्ट्वा लोकस्य उपकरोति। व्यसने अभ्युदये च बुद्धिमवस्थापयति। व्यसने नाम कष्टकाले इत्यर्थः। व्यसनं नाम इदानीम् अत्र अस्मिन् सन्दर्भे व्यसनशब्दस्य सुरापानादिव्यसनं न, अत्र व्यसनशब्दस्य कष्टकालः इत्यर्थः। अर्थात् शत्रुराज्येन आक्रान्तः शत्रुराज्येन कृते आक्रमणे सति अथवा प्राकृतिकविपदायां सत्याम् एतादृशेषु सन्दर्भेषु कथं राजा आत्मानं स्थिरं स्थापयति, तत् स्थिरस्थापने आन्वीक्षिकी सहकरोति। तथैव अभ्युदये, यदा अभ्युदयः भवति तदा अतीव प्रसन्नतायाम् पीडितः यथा न स्यात् तदर्थम् आन्वीक्षिकी सहकरोति। एवं व्यसने अभ्युदये च उपकरोति, बुद्धिमवस्थापयति, स्थिरं स्थापयति। यदा भगवद्गीतायाम् उच्यते खलु सुखदुःखे समे कृत्वा लाभालाभो जया जयौ इति। तत् स्थिरं भवति मनः इत्यर्थः अन्वीक्षिक्य। एवञ्च प्रज्ञावाक्यक्रियावैशारद्यञ्च करोति। प्रज्ञावैशारद्यं करोति। प्रज्ञा नाम भूतवर्तमानभविष्यादिज्ञानं तेषां सम्यक् अद्य यत् प्रवर्तमानमस्ति भूतस्य ज्ञानं, वर्तमानस्य ज्ञानम् एवं भविष्यस्य चिन्तनम्, एतत् तृतीयं प्रज्ञा इति उच्यते। एवं च प्रज्ञावैशारद्यं करोति। वाक्यवैशारद्यं करोति। कुत्र कथं कियत् वक्तव्यम् इत्येतत् बोधयति। क्रियावैशारद्यं करोति। क्रियायां कथं सुष्ठु कार्यं कर्तव्यं, कुत्र कियत् कथम्, एतत् सर्वं त्रिषु अपि युज्यते। एवम् एतद्वैशारद्यं पाण्डित्यं ददाति आन्वीक्षिकी। अतः आन्वीक्षिकी अपेक्षिता एव। तर्हि त्रयी किमर्थम् अपेक्षिता? राजा यदि त्रय्याः अध्ययनं न करिष्यति, कर्मादिकं न करोति, तर्हि यथा राजा तथा प्रजा इति नियमेन प्रजाः अपि तन्न करिष्यन्ति। अतः त्रयी अवश्यम् अध्येतव्या इति त्रय्याः अपेक्षा तत्र प्रदर्शिता। वार्ता इदानीं यदि वार्ता न स्यात्, वार्ता नाम यथा मया पूर्वमुक्तं कृषिः, पाशुपाल्यं, वाणिज्यम्, एतत् त्रितयमपि स्वयं क्रियते, आत्मनिर्भरता अत्र दृश्यते। यदि एताः विद्याः न स्युः, राज्ये एताः विद्याः न स्युः, तर्हि सर्वाः अपि प्रजाः सर्वदापि सेवाभावमेव चिन्तयिष्यति। कस्यचित् अधीने मया कर्म कर्तव्यं, राज्ञः अधीने मया कर्म कर्तव्यं, मया गवर्नमेंट जॉब एव प्राप्तव्यं, मया अन्यत् किमपि कर्तुं मया न ज्ञायते। अहं कृषिं न जानामि, वार्तां न जानामि, कृषिं न जानामि, पाशुपाल्यं न जानामि, वाणिज्यं न जानामि, तर्हि किं कर्तव्यं? यथा राजा वदति तथा तस्य किञ्चित् कर्म मया कर्तव्यं। चाणक्यः तन्नेच्छति। चाणक्यः वदति समाजः आत्मनिर्भरः स्यात्, स्वयं किञ्चित् कर्तुं समर्थः स्यात्, सर्वदा सर्वकारनिर्भरः न स्यात् इति। अतः वार्ता अपि काचित् विद्या अपेक्षिता। राजा यदि तदधीते, प्रजा अपि तदधीते। राजा यदि वार्ताविषये जानाति, सः प्रजाः प्रेरयति। तदर्थं वार्ता अपि अपेक्षिता। आन्वीक्षिकी तिसॄणामपि विद्यानां प्रदीपः भवति। आन्वीक्षिकी प्रबला विद्या। एतासु चतस्रुषु विद्यासु आन्वीक्षिकी प्रबला विद्या। अत एव चाणक्यः वदति प्रदीपः सर्वविद्यानाम्, उपायः सर्वकर्मणाम्, आश्रयः सर्वधर्माणां, शश्वदान्वीक्षिकी मता। सर्वासामपि विद्यानां प्रदीपः भवति, प्रकाशयति विद्यां। कुत्र का विद्या उपयोक्तव्या, कथम् उपयोक्तव्या इति दर्शयति आन्वीक्षिकी। उपायः सर्वकर्मणां, सर्वेषामपि कर्मणाम् उपायः भवति, ऐडिया ददाति। आश्रयः सर्वधर्माणां, सर्वेषामपि धर्माणाम् आश्रयः, पोषयति, आश्रयः भवति। एतदुपरि एव धर्माः तिष्ठन्ति। शश्वत आन्वीक्षिकी मत, सर्वदापि आन्वीक्षिकी प्रदीपः भवति, उपायः भवति, आश्रयः भवति इति आन्वीक्षिकी विचारः। तत्र काचित् कथा अस्ति, तां कथां शृण्मः, येन आन्वीक्षिकी विषये किञ्चित् इतोपि स्पष्टता स्यात्। कदाचित् एकस्मिन् ग्रामे एकः ब्राह्मणपरिवारः प्रतिवसति स्म। तत्र
बहूनां वर्षाणाम् अनन्तरं ब्राह्मणी एकं पुत्रं जनयति। ततः एकस्मिन् दिने ग्रामे एवम् अटन्तौ उभावपि ब्राह्मणी ब्राह्मणौ मध्ये मार्गम् एकत्र एकं नकुलं पश्यतः। नकुलस्य सम्पूर्णे शरीरे व्रणाः आसन्। एतद् दृष्ट्वा ब्राह्मणी अतीव खिन्ना। सा ब्राह्मणं प्रति ब्रवीति, हे आर्यपुत्र, पश्य, अत्र एकः नकुलः व्रणितः वर्तते। किम् आवाम् एनं नकुलं गृहं नीत्वा अस्य व्रणादिनिवारणं कृत्वा एनं पालयामः? ब्राह्मणः तस्याः वचनं श्रुत्वा अतीव आनन्दितः अङ्गीकरोति। तं नकुलं स्वीकृत्य ते गृहं गच्छन्ति। गृहे सम्यक् पोषणेन सः नकुलः पुनः जीवनं प्राप्नोति। तस्य व्रणाः सर्वेपि निर्गच्छन्ति। ततः नकुलः तेन बालेन सह वर्धमानः आसीत्। ब्राह्मणपरिवारः तमपि स्वपरिवारत्वेन मन्वते स्म। ब्राह्मणपरिवारः तं नकुलमपि स्वपरिवारत्वेन मनुते स्म। सः नकुलः बालेन सह क्रीडति स्म, बालं रञ्जयति स्म। एवं च बालः चेदपि अनेन सह सम्यक् अस्य व्यवहारः भवति स्म नकुलेन सह। कालः एवं क्रमेण गच्छति स्म। एकस्मिन् दिने गृहे जलं नासीत्। एतद् दृष्ट्वा ब्राह्मणी ब्राह्मणं ब्रवीति, पश्यतु, आन्दोलिकायां पुत्रः शेते, भवान् तं पश्यतु, अहं किञ्चित् कूपात् जलमानयामि। कूपः तस्मात् गृहात् बहु दूरे आसीत्। अतः ब्राह्मणी घटं स्वीकृत्य कूपात् जलमुन्नेतुं निर्गच्छति। ब्राह्मणः कञ्चित् कालं पश्यति, पश्चात् जामितया पीडितः सोऽपि किञ्चित् बहिर्गत्वा भिक्षाटनं कृत्वा आगच्छामि इति पुत्रं तत्रैव गृहे विहाय सोऽपि निर्गच्छति। तस्मिन्नेव काले तत्र कश्चित् कृष्णसर्पः अन्तः प्रविशति। कृष्णसर्पः मन्दं मन्दम् आन्दोलिका सविधे गच्छति। एतद् दृष्ट्वा नकुलः आदौ व्यग्रः। सः झटिति सर्पस्य उपरि आक्रमणं करोति। सर्पेण सह महद्युद्धं प्रवर्तते। ततः सर्पः तत्र मृतः भवति। सर्पः छिन्नः भिन्नः भवति। नकुलस्य मुखे रक्तमासीत्। नकुलः आनन्दितः आसीत् यत् अहं तं बालं रक्षितवान् इति। सः एनाम् आनन्दवार्तां मात्रे श्रावयितुम् अतीव उत्सुकः आसीत्। माता आगच्छति। द्वारसमीपे यदा माता तिष्ठति, नकुलः झटिति बहिरागत्य कूर्दनं कुरुते। नकुलस्य मुखे रक्तं दृष्ट्वा ब्राह्मणी भीता भवति। संशयः जायते, अयं नकुलः कदाचित् मम पुत्रं हतवान् स्यात्, अतः मुखे रक्तमस्ति इति। झटिति सा पार्श्वे अविचिन्त्य, किञ्चिदपि अविचिन्त्य पार्श्वे विद्यमानं दण्डमेकम् उन्नीय नकुलस्य शिरसि प्रहृत्य नकुलं मारयति। नकुलः तत्रैव हतः। अन्तः गत्वा यदा पश्यति तदा पश्यति बालः हसति। पार्श्वे एव कश्चन सर्पः मृतः दृश्यते। एतद् दृष्ट्वा स्वकीयम् अज्ञानम् आतुरतां च वीक्ष्य, आतुरतां च अवलोक्य खिन्ना भवति ब्राह्मणी। किमर्थं मया पूर्वं न चिन्तितं, युक्तायुक्तविवेकः कुतः न कृतः, मया कुतः अन्तः गत्वा एकवारं न परिशीलितं, किं प्रवृत्तमिति इति खिन्ना, अतीव खिन्ना। परन्तु समयस्तु अतीतः। इदानीं खिन्नत्वे सति को लाभः? इयं कथा भवद्भिः पूर्वं बहुधा श्रुता स्यात्, परन्तु अन्वीक्षिकी दृष्ट्या शृण्वन्तु। पश्यन्तु, यदि ब्राह्मणी पूर्वमेव यदि सम्यक् अवलोक्य विचारं कृत्वा यदि निर्णयं स्व्यकरिष्यत्, तर्हि तस्याः द्वितीयः पुत्रः नकुलः जीवन् अभविष्यत्। परन्तु न तथा अभूत्। तस्याः आतुरता अत्र नकुलस्य मरणे कारणमभूत्। आन्वीक्षिकी विद्या अस्याम् अवस्थायां मनः शान्तं स्थापयति, निर्णयार्थं कालं ददाति। अतः आन्वीक्षिकी विद्या राज्ञे अतीव मुख्या भवति इति। भवतु, इदमस्ति आन्वीक्षिकी विषये।